यस्तावत् This चर्चा call is आसीत् now being recorded. उपसर्गादृति धातु इति सूत्रे धातुग्रहणं किमर्थम् इति विषयम् आदाय यस्तावत् चर्चा कृता आसीत् पुनः सा एव पंक्तिः इदानीं पठ्यते। उपसर्गेणैव धातो राक्षेपे सिद्धे धातौ इति योग विभागेन पुनर्वृद्धि विधानार्थम् इति एषा पंक्तिः तत्र लिखिता वर्तते मूले सिद्धान्त कौमुद्यां ग्रन्थकारेण। तत्र एषा पंक्ति किमर्थं लिखिता तर्हि क्रियायोगे उपसर्ग संज्ञा भवति। उपसर्गाणां यद् उपसर्गत्वम् अस्ति तत् क्रियायोगे एव उपसर्गाणाम् उपसर्गत्वम्। अतः उपसर्गपदेनैव क्रियायोगत्वात् उपसर्गपदेनैव धातोराक्षेपः स्वतः सिद्धः। पुनः तदर्थम् अत्र सूत्रे उपसर्गादृति धातौ इत्यस्मिन् सूत्रे धातुग्रहणं किमर्थं सूत्रकारेण धातुग्रहणं किमर्थं कृतम् इति प्रश्नः। तर्हि तस्य उत्तरं दत्तं तेन ऋत्यकः इति पाक्षिकोऽपि प्रकृतिभावो न भवति। धातुग्रहणं धातौ इति योग विभागेन पुनर्वृद्धि विधानार्थम्। तत्र चर्चा इयमस्ति उपअग्रे रिच्छति उपार्च्छति प्रअग्रे रिच्छति प्रार्च्छति इत्यत्र ऋत्यकः एकं सूत्रं वर्तते। पदान्तात् अकः परस्य पदान्तात् अकः परे ऋति परे ह्रस्वः भवति। ह्रस्व समुचितः प्रकृतिभावो भवति। ह्रस्व विधायकं तत् सूत्रं वर्तते। अनन्तरं ह्रस्वानन्तरं तत्र प्रकृतिभावं तत् सूत्रं शास्ति। अतः पाक्षिक प्रकृतिभाव विधायकं सूत्रं वर्तते ऋत्यक इति सूत्रम्। अत्र पुनः धातुग्रहणं तम् एव प्रकृतिभावं बाधयितुं सूत्रकारेण कृतम्। अन्यथा तु धातुग्रहणस्य कापि आवश्यकता नास्ति। धातुः इति पदस्य आक्षेपस्तु उपसर्गेण उपसर्ग पदादेव स्वयमेव सिद्धः वर्तते इति। तत्र धातौ इति उपसर्गादृति धातौ इत्यस्मिन् सूत्रे सूत्रस्य योग विभागं सम्पाद्य धातौ इति पृथक् सूत्रं कृत्वा तत्र उपसर्गादृति इति सूत्रम् अनुवर्त्य पुनः वृद्धि विधानार्थम् इत्यस्य तात्पर्यं वर्तते यत् वृद्ध्यनन्तरं पुनः वृद्धिर्भवेत् न किमप्यन्यत् भवेत्। प्रकृतिभावादिकं यत् किमपि प्राप्नोति तत्सर्वं न भवेत्। एतदर्थं धातौ इति सूत्रे ग्रहणं कृतम् अस्ति इति यः चर्चा आगता आसीत् सा इदानीं पुनः स्मार्यते स्मारिता वर्तते। इदानीम् अग्रे चलामः। सूत्रम् आगच्छति वाक्याक्षरे। गुरुजी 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 मम मम वक्तव्यमस्ति। मल्लि आगच्छति इत्र आ इति उपसर्ग आसृष्टे आगच्छति आगच्छति आ इति उपसर्ग आगच्छति आ इति उपसर्ग
उपसर्ग क्रिया जो के ते प्राग धातो आ इति उपसर्ग। हाँ, हाँ क्या हाँ आ हाँ श्रूयते भवता? हाँ, श्रूयते श्रूयते। हाँ, तो आगच्छति मान लीजिए आ जन्म, इसमें तो जो आ जन्म है इसमें तो जो है आ तो उपसर्ग नहीं है, ये तो आ तो अव्यय है। वो संशय दूरी करने के लिए भी तो धातु देना पड़ेगा। मान तत्र लीजिए आजन्मित्यत्र का जैसे मैंने हाँ आ हाँ जन्म लालित, आजन्म। आ क्षीरपाद, आ भूमि नत, तो इधर जो आ जो है, ये आ जो मान लीजिए आ तो ये जो आ है ये इधर उपसर्ग नहीं है, ये अव्यय है। ये मान लीजिए मेरा कहना है, मान लीजिए सर्वत्र मान लीजिए आ उपसर्ग मान लीजिए क्रियाजोग जो होता है ना, क्रिया सब जगह पर नहीं है। जैसे आ देखिए ना, आ तो होता नहीं, ये मेरा ख्याल में आया, हो सकता है मैं गलत हूँ। मेरा जो संशय है वो आप दूर कर दीजिए। हाँ सार श्रूयतामिदानीं यत् हाँ क्रियायुक्ता प्रादयः तं प्रत्येव गत्युपसर्ग संज्ञा। गति संज्ञा उपसर्ग संज्ञा कदा भवति? यत् क्रियायुक्ता प्रादयः भवन्ति तत्र उपसर्गाणाम् अव्ययत्वं तु निर्बाधमेव। ये उपसर्गा भवन्ति ते अव्ययपदानि तु तानि सन्ति एव, तत्र चिन्ता नास्ति। तत्र अव्ययम् अस्ति वा, गतिसंज्ञा अस्ति वा, उत उपसर्गसंज्ञा अस्ति वा, तत्र चिन्ता नास्ति। परन्तु यत् क्रियायुक्ता प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञा। अतः गतिसंज्ञा उपसर्गसंज्ञा तं धातुम् एव आश्रित्य भविष्यति। यत् यत् यं धातुं प्रति युक्तम् उपसर्ग ये यानि उपसर्गपदानि यं धातुं प्रति युक्तत्वं येषाम् उपसर्गाणाम् अस्ति तं धातुं प्रत्येव तस्य गतिसंज्ञकत्वम् उपसर्गत्वं वा सिद्ध्यति, नान्यत्र। इत्येवं मनुष्यकृत्य वो लिखा है धातु, क्योंकि इधर उपसर्ग ही है। इधर मान लीजिए प्रवचनीय और गति कुछ नहीं है, इधर उपसर्ग, इसीलिए वो धातु रख दिया। क्योंकि वो धातु नहीं, तो धातु रखने का ये जरूरी है। जब ये मत सोचो ये कर्म प्रवचनीय गति नहीं है, ये केवल उपसर्ग ही है, इसीलिए वो धातु दिया है। ये मेरा कहना है। ये तुम संशय मत करो, इधर जो है उपसर्ग रीति धातु, ये क्योंकि मान लीजिए धातु नहीं देगा तो आ देख के तो समस्या हो जाएगा। ये प्रवचन कर्म प्रवचनीय हो सकता है, गति न वो नहीं होगा। केवल धातु देने से केवल उपसर्ग ही होगा, ये वो बोलना चाहता है। ये उसका मन की इच्छा है, ये मेरा ख्याल है। हाँ हाँ, यत् क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञकत्वम्। तात्पर्यम् इदमेव अस्ति। तात्पर्य यह है कि यहाँ पर धातु ग्रहण इसीलिए किया गया है कि उपसर्ग से परे। अब यहाँ प्रश्न ये उठता है कि उपसर्ग संज्ञा धातु में ही होती है, तो उपसर्ग पद से ही धातु का अर्थ अपने आप आ जाएगा। पुनः यहाँ पर धातु ग्रहण क्यों किया, ये इस तरह से ग्रंथकार वहां आक्षेप करते हैं। तो उसका वो समाधान कर रहे हैं यहाँ पर कि धातु इति योग विभाग करके हम कोई अन्य और दूसरी विधियां प्राप्त हो रही हैं वो न हो। वैसे वास्तव में इसका मंथन किया जाए तो इन्होंने जो उत्तर दिया है उसका फल दिखाया है कि तेन ऋत्विकः इति पाक्षिकोऽपि प्रकृतिभावोऽत्र न भवति। ऋत्विकः सूत्र से यहाँ अत्र उपार्क्षति में प्रार्क्षति में प्रकृतिभाव प्राप्त नहीं है वास्तव में देखा जाए तो। और प्राप्त क्यों नहीं है? प्रकृतिभाव इसलिए प्राप्त नहीं है क्योंकि प्रकृतिभाव ह्रस्व जहां होता है वहीं उस ह्रस्व को ही कुछ गुण वृद्धि इत्यादि न हो उसको रोकने के लिए ही वहां प्रकृतिभाव किया गया है। इसीलिए ऋत्विका सूत्र से पूर्व में जो सूत्र है एको सवर्ण साकल्य से ह्रस्वश्च, इस सूत्र में जो चकारक ग्रहण किया है उस चकारक ग्रहण का प्रत्याख्यान कर दिया भाष्यकार ने। भाष्यकार ने वहां साफ साफ लिखा है कि चकारक ग्रहण की कोई आवश्यकता नहीं है, ह्रस्व विधान सामर्थ्यादेव प्रकृति भावे सिद्धे।
पुनः तत्र चकार ग्रहण न कर्तव्यम, ऐसा चर्चा आई है वहां पर। तो वास्तव में इन्होंने मूलकार ने यहाँ जो फल दिखाया है कि उपार्क्षति प्रार्क्षति में यहाँ ऋतिका से प्रतिभाव नहीं होगा। ऋतिका तो प्रतिभाव वही करता है जहां ह्रस्व हो गया हो। ह्रस्व होने के बाद ब्रह्मा अग्रे ऋषि, यहाँ पर ब्रह्मा में आको ह्रस्व हो गया। अब ह्रस्व होने के बाद ब्रह्म ऋषि इत्यत्र पुनः आद्गुण इत्यनेन गुणो न भवेत्। एक ह्रस्वात्मकं यत् कार्यं जातम् अस्ति तत्र पुनः गुणात्मकं कार्यं न भवेत्। एतदर्थं तत्र पाक्षिक प्रकृतिभावस्य विधानं वर्तते। वस्तुतः पाक्षिक ह्रस्वः वर्तते, प्रकृतिभावः पाक्षिकः नास्ति। यस्मिन् पक्षे ह्रस्वः भवति तस्मिन्नेव पक्षे प्रकृतिभावः भविष्यति। अन्यथा तो ह्रस्वाभावे तत्र प्रकृतिभावोऽपि नास्ति, ब्रह्मर्षिः इति शब्दोऽपि भवति। अतः अत्र उपार्चति प्रार्चति इत्यत्र ह्रस्वस्य चर्चैव नास्ति। अत्र तो उप अग्रे रिच्छति प्र अग्रे रिच्छति इत्यस्यां दशायां गुणस्य प्राप्तिर्भवति। सा च स च गुणः उपसर्गान्तरिति धातु इति सूत्रेण बाध्यते। अथ च अनेन सूत्रेण तत्र वृद्धि क्रियते। अतः प्रार्चति उपार्चति इति प्रयोगयोः सिद्धिर्भवति। अत्र ऋत्यकः इति सूत्रस्य प्राप्तिरेव नास्ति। ऋत्यकः इति सूत्रं तु तत्रैव प्राप्नोति यत्र दीर्घात्मकं यत्किमपि अस्ति तस्य ह्रस्व विधानाय ऋत्यकः इति सूत्रं प्राप्नोति। अतः अस्य चर्चैव नास्ति। फलं यत् दृष्टम् अस्ति तत् अत्र न संघटते। तथापि ग्रंथकारेण अत्र एषा पंक्तिर्लिखिता। सा किमर्थं लिखिता इति अत्र तु प्रार्च्छति उपार्च्छति इत्यत्र नास्ति अस्य संगति, परन्तु अन्ये प्रयोगाः भवन्ति। तदर्थम् अत्र तम् आनयति, ऋत्तिका इति सूत्रम् आनयति, स्मारयति। ऋत्तिका इत्यनेन पाक्षिकः यः प्रकृतिभावो भवति सः प्रकृतिभावो अत्र न भवेत् इति तस्य कश्चित् एवमेव तत्र उक्तिः वर्तते काचित्। वस्तुतः अस्य उदाहरणम् अत्र उपार्च्छति प्रार्च्छति इत्यत्र प्रकृतिभावस्य प्राप्तिरेव नास्ति। अथ च पश्यन्तु भवन्तः, उप अग्रे रिच्छति इत्यस्यां दशायां ऋत्तिका सूत्रं कथं प्रवृत्तिम् अर्हति। तत्र तु ह्रस्वविधायकं सूत्रं वर्तते मूलरूपेण। ह्रस्वानन्तरमेव तत्र ह्रस्वस्य कृते ह्रस्वे तत्र पुनः गुणादिकं न भवेत्। एतदर्थं प्रकृतिभावस्य तत्र चर्चा आगमिष्यति। अग्रे पुनः सूत्रमेव आगमिष्यति ऋत्तिका इति सूत्रं। वस्तुतः उप अग्रे रिच्छति इत्यत्र तत्र ह्रस्वादिकं कार्यं किमपि न भवति। परन्तु पश्यन्तु भवन्तः, यदि ह्रस्वादिकं कार्यं नास्ति तर्हि यदा वृद्धिर्भवति, आर् इति वृद्धिर्भवति, उपार् इति जाते, तर्हि अन्तादिवच्यति सूत्रेण योऽयमेकादेशः स पूर्वस्य अन्तवत् इति पूर्वान्तवद्भावेन अत्र कथञ्चित् दीर्घत्व उपार् आर् इति दीर्घः आगतः, तस्य ह्रस्वकरणाय यदि ऋत्तिका सूत्रम् अत्र आनीयते तर्हि तदपि समीचीनतां न याति। यतोहि तत्र पदान्त पदस्य अनुवृत्तिर् एको सवर्णे साकल्यस्य ह्रस्वश्च इति सूत्रात् तत्र पदान्तः अपि पदान्तम् अपि पदम् अनुवर्तते। पदान्तः पदस्य अन्ते स्थितः यः स्थितं यत् अक् इत्यस्य अत्र च उपार् इत्यत्र वृद्धौ कृते सत्यपि अन्तादिवच्यति सूत्रसहकारेण यदि अत्र पूर्वान्तोद्भावेन आकारस्य ह्रस्वादिकं कर्तुं यदि सूत्रमेतद् आगच्छेत् तर्हि यतोहि तत् सूत्रम् अत्र तु पदान्ते अत्र भविष्यति न तु आकारः। अतोपि ऋत्तिका सूत्रस्य प्राप्तिर्नास्ति। अतः एषा चर्चा महती चर्चा अत्र वर्तते।
पुनः कदाचित् प्रसङ्गः भविष्यति तदा अस्य निराकरणमपि विधास्यते। किमर्थं एषा पङ्क्तिः अत्र ग्रन्थकारेण लिखिता वर्तते, एतत् सर्वं विचारणीयम् अस्ति। अत्र महती चर्चा कर्तव्या वर्तते, परन्तु अत्र ये कोमलमतयः अस्माकं ये छात्राः वर्तन्ते तेषां कृते तु अनेनैव प्रकारेण एषा पङ्क्तिः गतार्था कर्तव्या। वस्तुतः अत्र पुनः कदाचित् प्रसङ्गः भविष्यति, तदा अस्मिन् विषये पुनः चर्चा कारिष्यते। अथ च इदानीम् अग्रे वयं गच्छामः। वासुप्यापिशले इति सूत्रम्। अस्तु अस्तु, वासुप्यापिशले इति सूत्रं वर्तते। अवर्णान्तादुपसर्गात् ऋकारादौ वा सुपि आपि सलेः। वा इति एकं पदं, सुपि इति द्वितीयं पदम्, आपि सले इति तृतीयं पदम्। अत्र उपसर्गात् ऋधातौ इति सूत्रं समग्रम् अनुवर्तते। अथ च आद्गुण इति सूत्रात् आद् इति पदम् आगच्छत्येव, अनुवर्तितमेव भवति। अतः तस्य येन विधिस्तन्तस्य इत्यनेन तन्तविधिः कृते सति आत् उपसर्गात् इत्यस्य अवर्णान्तात् उपसर्गात् इति अर्थः तन्तविधिः कृते तन्तविधौ सत्यां तत्र अदन्तात् अवर्णान्तात् उपसर्गात् इति अर्थः पूर्वसूत्रवत् अत्रापि प्रत्येतव्यः। अत्र ऋकारादौ सुप् धातौ परे पूर्वपरयोः स्थाने वृद्धिरेकादेशो वा स्यात् इति अर्थं कर्तुम् अत्र वा ग्रहणम् इति कृतं वर्तते। वा इति विकल्पार्थकः वर्तते। आपिशले ग्रहणं तावत् नास्ति विकल्पार्थकः, अपि तु आदरसूचनार्थम् अत्र आपिशले महर्षेर् ग्रहणं नाम ग्रहणं कृतं वर्तते सूत्रकारेण। यत् धन्यविदं व्याकरणशास्त्रं पाणिनिशास्त्रं यत्र महर्षे आपिशले अपि मतम् उपस्थाप्यते इति कृत्वा महर्षिम् आपिशलिम् आदरार्थं तत्र अत्र आपिशलि ग्रहणं वर्तते। यद्यपि अत्र भवद्भिः वक्तुं शक्यते यत् आपिशलि मते अस्ति, पाणिनेर्मते नास्ति, अतः आपिशलि ग्रहणादेव विकल्पार्थः आगमिष्यति। पुनः अस्मिन् सूत्रे वा ग्रहणं किमर्थम् इति या मनसि जिज्ञासा उत शङ्का भवति, तां शङ्कां निवारयितुम् अत्र उच्यते यद् आपिशलि नास्ति विकल्पार्थकं, यद् आपिशलि ग्रहणं पूजार्थम्। अस्तु, अत्र उपसर्गात् ऋति धातु इत्यतः ऋत् इति पदम् आगच्छति, अतः ऋकारादौ धातौ परे। परन्तु ऋकारादौ धातौ एव नास्ति, तत्र सुपि धातौ इति सप्तम्यन्तं पदं वर्तते, सुपि इत्यपि सप्तम्यन्तं वर्तते। अतः तस्य अन्वयः भविष्यति। अतः ऋकारादौ शुभ धातौ परे, तत्र यस्मिन् विधिस्तदादावल् ग्रहणे रीत्या ऋत् इत्यनेन ऋकारादिः इत्यर्थः भविष्यति। अतः ऋकारादौ शुभ धातौ परे पूर्वपरयोः स्थाने वृद्धि एकादेशः भवति विकल्पेन। आपिशलि ग्रहणं पूजार्थम् उदाहरणं वर्तते प्रार्सभीयति, प्र अग्रे ऋषभीयति। ऋषभीयति इत्यत्र ऋषभ इति सुबन्तं पदं वर्तते, ततः ऋषभीयति इति सुप् धातुः अत्र संजातम् अस्ति। अतः ऋषभीयति इति सुप् धातुः वर्तते, अतः तत्र ऋकारादित्वमपि आयाति। ऋकारादित्वं तु सुतः एव अस्ति, आत्मनः ऋषभम् इच्छति इति ऋषभीयति। ऋषभम् आत्मनः इच्छति इत्यर्थे सुप आत्मनः किच् इत्यनेन सूत्रेण किच् प्रत्यये कृते सति सनादन्ता धातुः इत्यनेन धातुसंज्ञा कृते सति ऋषभीयति इत्यस्य धातुत्वं वर्तते, ऋकारादित्वम् अपि वर्तते। अथ च सुप् धातु अपि एषा एतत् पदम् अत्र ऋषभीयति इति सुप् धातु पदं वर्तते। अतः
ऋकारादौ शुभ धातौ परे सति अत्र प्र उपसर्गात् ऋकारादौ शुभ धातौ परे सति प्र इति उपसर्गोऽपि अवर्णान्तः उपसर्गः वर्तते। अर्थः अवर्णान्तात् उपसर्गात् ऋकारादौ शुभ धातौ परे सति अत्र पूर्वपरयोः वृद्धिरेकादेशः जातः। अत्र भवद्भिः वक्तुं शक्यते यद् एतत्तु पूर्वसूत्रेणैव अत्र वृद्धिर् कर्तुं शक्यते। किमर्थम् एतत् सूत्रम् आवश्यकम्? प्रार्श्वीयति इत्यत्रापि उपसर्गात् धातु इति सूत्रेणैव वृद्धिरेकादेशः कर्तुं शक्यते। किमर्थम् एतत् सूत्रम्? तर्हि तत् सूत्रं नित्यं वृद्धि रेकादेशं शास्ति। एतच्च सूत्रं विकल्पेन विकल्प विधानार्थम विकल्प विकल्प करणार्थम् अत्र एतत् एतदर्थं सूत्रमेतत् आरचितं भगवता पाणिनिना। अस्तु, प्रार्श्वीयति इति प्रयोगः अथ च वृद्ध्यभावदशायाम् आत्मगुणः इत्यनेन गुणे कृते सति प्रार्श्वीयति इत्यपि प्रयोगः भवेत्। एतदर्थम् अत्र अस्य सूत्रस्य संरचना वर्तते। अन्यथा तु प्रार्श्वीयति इति प्रयोगस्य सिद्धिस्तु पूर्वेणैव सूत्रेण भवितुमर्हति। अत्र केवलं विकल्पार्थं प्रार्श्वीयति इति प्रयोगस्यापि सिद्धिः यथा भवेत्, एतदर्थम् अस्य सूत्रस्य आवश्यकता वर्तते। अत्र ऋकारादौ धातु इत्यत्र सावर्ण्यात् लृवर्णस्य अपि ग्रहणं वर्तते। ऋकारस्य एव सवर्णः ऋकारः अपि अस्ति। अतः ऋकारादौ धातु इत्यस्य तात्पर्यं ऋकारादौ शुभ धातु परेपि अनेन सूत्रेण वृद्धिरेकादेशः करिष्यते। अतः उपालकारीयति उपलकारीयति इति प्रयोगयोरपि सिद्धिर्भविष्यति। उप इति उपसर्गात् तत्र लृकारीयति आत्मनः लृकारम् इच्छति इति लृकारीयति इति प्रयोगे अत्र उपग्रे लृकारीयति इत्यस्याम् अवस्थायां लृकारादौ धातौ परेपि अनेन सूत्रेण पूर्वपरयोः स्थाने वृद्धिरेकादेशः आल् इति क्रियते। अतः उपालकारीयति इति प्रयोगः वृद्ध्यभावदशायाम् आत्मगुणः इत्यनेन सूत्रेण अल् लपरत्वं कृत्वा अल् इति आदेशं गुणादेशं विधाय उपलकारीयति इत्यपि प्रयोगः यथा भवेत्। एतदर्थम् अत्र अस्य सूत्रस्य संरचना इति भवद्भिः अवगतम्। अनन्तरं तत्र शंका क्रियते यद् उपग्रे रीकारीयति, यदि उत्तरे दीर्घ रीकारः भवेत् तदापि किं वृद्धि भवितुमर्हति वा? तदर्थं ग्रन्थकारः वदति यत् नैव तपरत्वात् दीर्घेन उपसर्गात् धृति धातु इत्यत्र ऋति इत्यत्र तपरकरणं कृतं वर्तते। ऋत् इति शब्दस्य सप्तमे एकवचने ऋति इति भवति। तो ऋत् इत्यत्र तपरकरणं वर्तते। तपरकरणात् तत्कालस्य बोधः भविष्यति। अतः दीर्घ रीकारः यदि उत्तरे भविष्यति तदा ऋकारेण रीकारस्यापि बोधो भवेत्। एतदर्थं दीर्घ रीकारेऽपि परे वृद्धिरेकादेशो न भवेत्। एतदर्थम् अत्र तपरकरणात् तत्र वृद्धिर्न भविष्यति। अतः तत्र तु उपरकार्यति, तत्र तु गुणरेकादेशः भविष्यति। अतः उपरकार्यति इत्येव प्रयोगः भविष्यति। अतः तपरत्वात् दीर्घेन उपरिकार्यति उपरकार्यति। तत्र अनेन सूत्रेण वृद्धिरेकादेशो न क्रियते। आहत्य एतत् सूत्रमेतं सोदाहरणं व्याख्यातम्। इदानीं नवीनं सूत्रम् आयाति एङि पररूपम् इति। यतोहि मूलस्य सिद्धान्तकौमुद्याः मूलस्य पाठनम् अस्माभिः करणीयम्। अथ च तस्य सोदाहरण व्याख्यापि कर्तव्या वर्तते। मध्ये मध्ये च व्याकरण सूत्राणां पौर्वापर्य रूपं यत्किमपि व्याख्यानम् अस्ति तदपि दातव्यम्। अतः इदानीं तत्सर्वं विधाय एङि पररूपम् इति सूत्रम् उपस्थाप्यते।
एङि पररूपम् इत्यत्र अस्य सूत्रस्य एङि इति सप्तम्येकवचने एकं पदं वर्तते, पररूपम् इति द्वितीयं पदं वर्तते। अस्य सूत्रस्य यो हि अर्थः ग्रन्थकारेण लिखितः अवर्णान्तादुपसर्गात् एङादौ धातोः परे पररूपमेकादेशः, अत्रापि पूर्वसूत्रात् धातु इति पदम् अनुवर्तते। तच्च एङ् इत्यत्र विशेष्यते, यस्मिन् विधिस्तदाविग्रहणे इत्यनेन न्यायेन अत्र एङादौ धातौ परे इत्यर्थः भविष्यति। आद्गुण सूत्रात् आदिति पदम् अनुवर्तते, उपसर्गात् दीर्घधातु इत्यतः उपसर्गात् इति पदम् आगच्छत्येव। अतः अत्रापि तदन्त विधिं विधाय अवर्णान्ताद् उपसर्गात् इत्यर्थः, एङादौ धातौ परे इत्यर्थः। अत्र तदादि विधिः तदन्त विधिः उभयोः विध्योः अत्र निदर्शनं वर्तते। अतः अवर्णान्ताद् उपसर्गात् एङादौ धातौ परे परयोः स्थाने पररूपमेकादेशः इति अस्य सूत्रस्य अर्थः संजायते। उदाहरणं वर्तते प्रेजते। प्रेजते इत्यत्र प्र अग्रे एजते इत्यस्याम् अवस्थायाम् अत्र आद्गुणः इत्यनेन गुणः प्राप्नोति, अथ च वृद्धिरेच इत्यनेन वृद्धिर् प्राप्नोति। तं प्रबाध्य एङि पररूपम् इति सूत्रेण परत्वात् अत्र पररूपः क्रियते। पररूपः इत्यस्य कोऽर्थः? पररूपः इत्यस्य कोऽर्थः? यथा पूर्वपरयोः स्थाने एकः वृद्धि आदेशः भवति, तर्हि वृद्धि इत्यस्य ज्ञानम् अस्ति। वृद्धिरादेः इत्यनेन वृद्धिपदस्य ज्ञानं वर्तते। पूर्वपरयोः स्थाने गुण एकादेशः क्रियते, तर्हि गुणपदस्यापि ज्ञानं वर्तते, अदेङ् गुणः। परंतु पूर्वपरयोः स्थाने अत्र पररूपम् एकादेशं अस्ति, तर्हि पररूपम् इत्यस्य को अर्थः? तो परस्य यद् रूपं वर्तते तस्मिन्नेव रूपे पूर्वे यः वर्णः वर्तते तस्य स्वरूपं परस्य रूपम् इव भवेत्। अतः पररूपम् अर्थात अत्र प्र अग्रे एजते इत्यस्याम् अवस्थायां पूर्वे वर्तते अकारः, प्र इति उपसर्गः अवर्णान्तः उपसर्गः वर्तते। अतः एजते इत्यस्मात् प्राक् कः अस्ति? अकारः वर्तते। तदनन्तरम् एजते इत्यत्र एकारः वर्तते। तर्हि पूर्वस्य यत् स्वरूपं वर्तते अरूपात्मकं, तत्स्वरूपं परस्य यत् स्वरूपं वर्तते एकारात्मकं तदिव भवति। अथ च तत्सर्वम् उभयोः स्थाने एक एव आदेशः, पररूपेकादेशः। अतः अकारम् एकारम् उभयोः स्थाने तत्र पररूपः या एकः एकाररूपः आदेशः स एव भविष्यति। एतदेव पररूपम्। अतः वस्तुतः प्र इति उपसर्गोत्तरवर्ती यः अकारः स अकारः स्वकीयम् अस्तित्वं तत्र परवर्तिनः एकारस्य स्वरूपे तत्रैव स्वकीयम् अस्तित्वं तत्रैव निलीयते। तस्यैव अकारस्य स्वरूपं तत्र एकारे निलीयते, तद्रूपम् इव भवति इति तदेव पररूपम् इति उच्यते। इति पररूपस्य काचित् व्याख्या मया अत्र कृता। वस्तुतः पूर्वरूपं पररूपम् इत्यस्य काचित् संज्ञा न भवति। यथा वृद्धि इति संज्ञा वर्तते, गुणः इति संज्ञा वर्तते। एतत्तु पररूपम् इति शब्दम् अत्रैव परस्य रूपमिव रूपं यस्य तत्पररूपम् इत्येवं रीत्या तस्य व्याख्यानं विधाय पररूपपदस्य अर्थः ज्ञातव्यः। अस्तु, अत्र पूर्ववर्तिनः अकारस्य स्वरूपं परवर्तिनः एकारस्य स्वरूपमिव संजातम्। अतः
तच्च उभयो स्थाने एकस्मिन्नेव काले भविष्यति, पूर्वपरयो उभयो स्थाने एक एव एकारः भविष्यति इत्येवं रीत्या पररूप संधि अत्र वक्तुं शक्यते। अतः प्रेजते इति रूपं भविष्यति, प्र अग्रे एजते, अकार एकार उभयो स्थाने एकार रूपः एकः आदेशः पररूप एकादेशः संजातः, अज्जीनं परेण संयोज्यं, तदनन्तरं प्रेजते इति रूपं संजातम्। एवमेव उपोषति इत्यत्रापि उप अग्रे ओषति इत्यत्रापि आद्गुणः इति गुणः प्राप्नोति, तं प्रवाद्य वृद्धिरेचितिनेन वृद्धि प्राप्नोति, तमपि प्रवाद्य अनेन सूत्रेण पररूपं क्रियते, परस्य रूपमेव रूपं क्रियते। पूर्वपरयोः स्थाने एकादेशः अत्र संजातः, अतः उपोषति इति प्रयोगस्य अपि सिद्धिर्जाता। अत्र पुनः ग्रंथकारः एकां पंक्तिम् आनयति, सः तत्र व्याख्याति इह वासुपि इत्यनुवर्त्य वाक्यभेदेन व्याख्येयम्। अत्र पुनः एका व्याख्या कर्तव्या। अस्मिन् सूत्रेपि वासुप्याविषये इति सूत्रस्मात् वासुपि इति पदमपि अनुवर्तनीयम्। अनुवर्त्य च वाक्यभेदेन अस्य व्याख्या एका अपरापि कर्तव्या, यद् एङादौ धातौ परे एव न पररूपेकादेशः, अपितु एङादौ शुभ धातौ वा विकल्पेन पररूपेकादेशः वासुपि इति अनुवृत्य। अतः एङादौ शुभ धातौ परेपि, यदा एङादौ धातौ परे तदा तु नित्यमेव पररूपेकादेशः, यदा एङादौ शुभ धातौ परे वर्तते तदा विकल्पेन पररूपेकादेशः इति ग्रंथकारस्य अभिप्रायः। अत्र तेन उपेडकीयति, उपैडकीयति, प्रोघीयति, प्रौघीयति इति प्रयोगयोः सिद्धिर् भविष्यति। उप अग्रे एडकीयति, आत्मनः एडकाम् इच्छति इति एडकीयति, अत्र एडकीयति इति शुभ धातुः वर्तते। अत्र सा एव प्रक्रिया कर्तव्या। सुपात्मनः क्यच् इत्यनेन क्यच् प्रत्यये कृते सति सनादिन्ता धातवः इत्यनेन धातुसंज्ञायां सत्याम् एडकीयति, आत्मनः एडकाम् इच्छति इति एडकीयति इति प्रयोगस्य सिद्धिर्जाता। एडकीयति इति शुभ धातुर्वर्तते, एङादिः वर्तते। अत्र वासुपि इति वाक्यं पदम् अनुवृत्य अस्य सूत्रस्य विकल्पेन व्याख्या जाता। तेन विकल्पे न पररूप एकादेशे कृते सति यदा पररूपः भविष्यति, पररूपं भविष्यति तदा तु उपेडकीयते इति रूपम्, और यदा च पररूपः भावः भविष्यति तदा वृद्धिर्भविष्यति, वृद्धिरेचित्तेन वृद्धिर्भविष्यति, तदा उपैडकीयति इति द्वितीयं रूपम्। एवमेव प्रअग्रे ओघीयति, एवमेव प्रअग्रे ओघीयति इत्यत्रापि विकल्पेन पररूपा एकादेशे कृते सति प्रोघीयति, पररूपा भावे वृद्धिरेचित्तेन वृद्धौ कृते सति प्रौघीयति इति रूपद्वयम् अत्र संजातम्। अत्रैव वार्तिककारः वार्तिकवचनं लिखति, एवे चानि योगे, एवे च अनियोगे। अनियोगो नियोगः कः तर्हि नियोगः अवधारणम्। तत्र ग्रन्थकारः लिखति नियोगः माने अवधारणम्। अवधारणम् इत्यस्य निश्चयात्मकः अर्थः। अवधारणम् इत्यस्य निश्चयार्थः भवति यदा एवकारः अनियोगार्थकः भवेत्, अर्थात् निश्चयार्थकः नास्ति, तदा एवकारेऽपि परे सति पूर्वपरयोः उभयोः स्थाने पररूप एकादेशः भवेत् इति वार्तिककारस्य अभिप्रायः। एवे चानि योगे, एवे च, अब एवे इति कथं भवति? एव इति अव्ययपदं वर्तते, एव इति अव्ययपदं वर्तते, तर्हि एवे इति कथं
एवे इति सप्तम्येक वचनं जातं तर्हि एव इति अव्ययस्य एव अनुकरणं कृत्वा एव इत्यस्य अनुकरणं कृत्वा एव शब्दात् पुनः सप्तम्येक वचने एवे इति रूपं भवति। तम एवे इति रूपम् अत्र एवे इत्यस्य तात्पर्यम् एव उत्तरे सति एव इति धातुर्नास्ति एकाराधि एव वर्तते परन्तु एव इति अव्ययपदं वर्तते धातुर्नास्ति अतः अत्र पररूपं कथमपि भवितुमेव नार्हति। अतः वार्तिककारः अत्र नवीनं वार्तिकवचनं लिखति यतो हि सूत्रकारेण कृतेन सूत्रेण अत्र पररूपं भवितुमेव नार्हति। अतः वार्तिककारः अत्र वार्तिकवचनं शास्ति यद् एव परे सत्यपि स च एवः कीदृशः एवस्य अत्र अनियोगः अर्थः भवेत्। नियोगो नाम अवधारणं निश्चयः और अनियोगः इत्यस्य न निर्धारणं न निश्चयः। यत्र अनिश्चयार्थकः एव शब्दः भवति तत्रैव पररूपं भवेत्। एतदर्थम् एतद् वार्तिकवचनं वर्तते। अतः उदाहरणं वर्तते क्व अग्रे एव भोक्ष्यसे क्व अग्रे एव भोक्ष्यसे। तो क्व अग्रे एव इत्यत्र वस्तुतः अत्र वृद्धिरेचित्तेन वृद्धिर्भवितव्या क्वैव इत्येवं रूपं भवेत् न तो क्वेव। परन्तु एतद् वार्तिक वचन बलात् अत्र क्व अग्रे एव भोक्ष्यसे कहीं भी खा लेंगे कोई ठिकाना नहीं है। किसी ने पूछा कहाँ खाएंगे क्व एव भोक्ष्यसे कहीं भी खा लेंगे माने कोई निर्धारण नहीं है कोई निश्चय नहीं है। तो यहाँ पर जो एव शब्द है वह अनिश्चयार्थक है अवधारणार्थक नहीं है अनियोगार्थक है नियोगार्थक नहीं है। अतः यहाँ पर अनियोगार्थक एव शब्द परे होने के कारण वार्तिक वचन बलात् अत्र पररूपं भवति। अत्र वृद्धि रूपः एकादेशः यद्यपि प्राप्नोति अवर्णात् एचि परे पूर्व परेयो स्थाने वृद्धिरेकादेशः अत्र भवितव्यः क्वैव भोक्ष्यसे इत्येवं रूपं भवितव्यं। परन्तु अत्र वार्तिक वचन बलात् अत्र वृद्धिरेकादेशो न भवति अपितु अनिश्चयार्थकः अयम् एव शब्दः अत्र वर्तते परे। अतः एतादृशे अनियोगार्थके एवकारे उत्तरे सति अनेन वार्तिक वचनेन अत्र पररूप संधिः क्रियते। पररूपं विधाय क्वेव भोक्ष्यसे क्वेव इति शब्दस्य निष्पत्तिर्भवति क्वेव भोक्ष्यसे। अनवक्लृप्तौ एव शब्दः स्वयं ग्रन्थकारः लिखति अत्र एव शब्दः कीदृशः वर्तते अनवक्लृप्तौ अवक्लृप्त्यर्थम् अत्र अवक्लृप्त्यर्थकः एव शब्दः नास्ति अपितु अनवक्लृप्त्यर्थकः अवक्लृप्तिः नियोगः निश्चयः अवधारणम् और यत्र न नियोगः न निश्चयः नावधारणं तत्र अनवक्लृप्तिः तस्याम् अनवक्लृप्तौ अत्र एव शब्दः वर्तते क्वेव भोक्ष्यसे इत्यत्र। अस्तु अनियोगे किम् किमर्थं सूत्रकारेण अनियोगः अनियोगे इति अर्थः कृतः तर्हि तवैव तव अग्रे एव इत्यस्याम् अवस्थायां कस्य इदं तस्य उत्तरं वर्तते तवैव तुम्हारा ही है। अर्थात यहाँ निश्चय हो गया यहाँ अवधारणार्थक एव शब्द है। यहाँ एव शब्द से अवधारण निश्चय अर्थ निकल रहा है ये किसी और का नहीं है ये तुम्हारा ही है। इस तरह का अर्थ बताने वाला एव शब्द है। इसलिए तब अग्रे एव यहाँ पर पररूप नहीं होगा। यहाँ पर पररूप क्यों नहीं होगा क्योंकि एवे चानियोगे सूत्र एवे चानियोगे जो वार्तिक वचन है वहीं पर पररूप करता है जहां एव का निश्चयार्थक न हो। जहां एव निश्चयार्थ वाला हो रहा है निश्चयार्थक हो रहा है वहां पर तो वह पररूप नहीं करेगा। पररूप नहीं करेगा तो वृद्धि हो जाएगी
तो तब अग्रे एव तवैव, यहाँ पर पररूप न होकर के वृद्धि से वृद्धि होकर के इस तरह से यह प्रयोग बनता है। अब हम आगे चलते हैं, अचोन्त्यादि टी, इस सूत्र की तरफ चलते हैं। यह सूत्र टी संज्ञा करने वाला सूत्र है। अचः इति एकम पदम, अन्त्यादि द्वितीयं पदम, टी इति तृतीयं पदम, आहत्य त्रिपदात्मकम् इदं सूत्रं वर्तते। अचः इत्यत्र या षष्ठी वर्तते, सा षष्ठी निर्धारणे वर्तते। निर्धारणे है ना, निर्धारणं नाम एतश्च निर्धारणम् इति एकं सूत्रं वर्तते तत्र कारके प्रकरणे, कि बहूनां मध्ये कस्यचित् एकस्य निर्धारणं, द्वयोर्मध्ये कस्यचित् एकस्य निर्धारणम् इत्येवं रीत्या तत्र गच्छतां गच्छत्सु वा धावन् शीघ्रः इत्येवं रीत्या तत्र कारके प्रयोगाः आयान्ति। अस्तु, अत्र अचः इत्यत्र या षष्ठी वर्तते सा निर्धारणे वर्तते। अचां मध्ये यो अन्त्यः, अचः बहुत सारे अच हैं, उन बहुत सारे अचों के बीच में जो अंतिम अच है, तो हो गया ना निर्धारण। बहुत सारे अच हैं, उन अचों के बीच में जो अंतिम अच है, यहाँ पर वही अर्थ ले रहे हैं। अचाम मध्ये यो स आदि यस्य, अंत्यादि है ना, अंत्यः वर्णः वर्तते आदौ यस्य, सः यस्य समुदायस्य, यस्य समुदायस्य आदौ स एव वर्णः, यह अचाम मध्ये अंतिमः अचः अचरूपेण स्वीक्रियते, तादृशः एव वर्णः यस्य आदौ अस्ति, तस्य समुदायस्य समूह विशेषस्य अनेन सूत्रेण टी संज्ञा क्रियते। यथा उदाहरणं ददामि, एकं शब्दस्वरूपं वर्तते मनस् इति शब्दस्वरूपं। मनस् इत्यत्र मकारोत्तरवर्ती अकारः अपि अच् वर्तते, न नकारोत्तरवर्ती अकारः अपि वर्तते। उभयोः अचोः मध्ये अंतिमः अचः वर्तते नकारोत्तरवर्ती अकारः। स अकारः कस्य आदौ वर्तते, सकारस्य आदौ वर्तते। तर्हि तादृशः समुदायः मनस् इत्यत्र अस् इति समुदायः, तर्हि तादृशस्य अस् समुदायस्य समग्रस्य अनेन सूत्रेण टी संज्ञा क्रियते। यत्र च एतादृशः नास्ति, अकारान्तः कश्चित् शब्दः वर्तते, यथा सकन्धु इत्यत्र शक शब्दः, तर्हि तत्र ककारोत्तरवर्ती अकारः वर्तते, सः कस्य आदौ वर्तते, सः व्यपदेश विद्भावेन स्वस्यैव आदौ वर्तते। अतः तादृशस्य अपि अचः टी संज्ञा अनेन सूत्रेण करिष्यते। अनया रीत्या मया अत्र टी संज्ञायाः स्वरूपम् अत्र भवतां समक्षम् उपस्थापितम्। अस्तु, अचां मध्ये यो अन्त्यः अचः स आदिर्यस्य तादृशस्य समुदायस्य टी संज्ञाम् एतत् सूत्रं शास्ति। अनन्तरम् उदाहरणम् आनयामः। वार्तिकवचनं वर्तते पररूप विधायकं वार्तिकं सकन्द्वादिषु पररूपं वाच्यम्। सकन्द्वादिषु गणपठितेषु शब्देषु पररूपं वक्तव्यम् इति अस्य वार्तिकस्य अर्थः। उदाहरण तच्च पररूपं टी संज्ञकस्य एव भविष्यति। तच्च पररूपं कस्य भवेत्, टी संज्ञकस्य एव पररूपम्। अर्थात् वार्तिकम् एतत् टी संज्ञकस्य पररूपं कर्तुम् अत्र वार्तिककारेण उपस्थापितम्। तच्च सकन्द्वादि गणपठितेषु शब्देष्वेव, न तु सर्वत्र। इत्येवं रीत्या अत्र अस्य वार्तिकस्य अभिप्रायः फलितार्थः अत्र ज्ञातव्यः। उदाहरणं वर्तते शकन्धुः, सकाम् अन्धुः सकन्धुः इत्येवं रीत्या तत्र समासः। सकानाम् अन्धुः सकन्धुः इत्येवं रीत्या तत्र समासः क्रियते। एते शब्दाः तादृशाः भवन्ति ये तत्र सकदेश स्थः अन्धुः, अन्धूनां कूपः
इत्येवं रीत्या तत्र अर्थः निस्सारणीयः। तो सक अग्रे अन्धुः इत्यस्याम् अवस्थायां सक शब्दः नास्ति कान्तः, अपि तु शक शब्दः अकारान्तः वर्तते। अतः सकानाम् अन्धुः शकन्धुः इत्यत्र अकारस्य टी संज्ञा अचोन्त्यादि टी इत्यनेन सूत्रेण क्रियते। अतः ककारोत्तरवर्तिनः अकारस्य टी संज्ञायां सत्यां तस्य एव टी संज्ञकस्य पररूपं कर्तुम् एतद् वार्तिकवचनं वर्तते। सकन्द्वादिस् पररूपं वाच्यम्। अत्र वस्तुतः सक अग्रे अन्धु इत्यत्र अकसवर्णे दीर्घ इत्यनेन दीर्घः भवितव्यः, परन्तु अनेन वार्तिकवचनेन सकन्द्वादिगणपठितेषु शब्देषु अत्र पररूपं क्रियते। पूर्वपरयोः स्थाने एकः पररूपेकादेशः परे वर्तते अन्धुः। अन्धुः इत्यत्र अकारः यः वर्तते, यादृशः अकारः वर्तते तादृशः एव अकारः उभयोः अकारयोः स्थाने पूर्वपरयोः उभयोः स्थाने एकः अकारादेशः कृते सति अज्जीनं परेण संयोज्यं कृते सति सकन्धुः इति शब्दस्य निष्पत्तिः। एवमेव कर्कन्धुः कर्काणाम् अन्धुः कर्कन्धुः इत्यत्रापि सकन्धुः इति वत् पररूपं ज्ञेयम्। कुलटा इति शब्दस्य सिद्धिः अटगतौ धातु वर्तते। अटतीति अटः पचाद्यच और स्त्रित्व की विवक्षा में टा प्रत्यय कर दीजिए और अटा इति रूपम भविष्यति। कुलानाम अटा इति कुलटा। कश्चित् शब्दः भविष्यति कुलटा काचित् स्त्री। कुलानाम अटा इति कुलटा। भिक्षार्थं वा काचित् भिक्षुणी अपि वक्तुं शक्यते। काचित् भिक्षुका वर्तते, सा भिक्षां गृहीतुं कुले कुले प्रत्येकस्मिन् तत्र प्रत्येककुलं गत्वा भिक्षां स्वीकरोति। एतदर्थमपि काचित् भिक्षुणी भिक्षुका वा तत्र कुलटा इति शब्देन वक्तुं शक्यते। अथ च काचित् तादृशी महिला या चरित्रहीना भवति तस्य वेश्या इति शब्दमिति कदाचित् व्यवह्रियते शास्त्रेषु। अतः कुलटा इति तस्य तादृशः अप्यर्थः आगच्छति। अस्तु, कुलटा इत्यत्र कुल अग्रे अटा, कुलानाम अटा कुलटा। अत्रापि कुलटा शब्दस्य सकन्द्वादिषु पाठात् अत्र लकारोत्तरवर्तिनः अकारस्य पररूपः एकादेशः उभयोः स्थाने पररूपेकादेशे कृते कुलटा इति शब्दस्य निष्पत्तिः। एवमेव अग्रे वाक्यं वर्तते सीमन्तः केशवेशे। वस्तुतः सीमान्तः शब्दः भवति। सीमा शब्दः अकारान्तोऽपि अस्ति नकारान्तोऽपि अस्ति। अतः अत्र सीमन्तः इति शब्दः कदा भवेत् तो यदा केशवेशः अर्थः भवेत्। केशानां विन्यासः एव केशवेशः। हम जब अपने केशों को संभालते हैं, मांग इत्यादि निकालते हैं केशों में, कंघी लेकर के हम मांग काटते हैं, केश विन्यास करते हैं, तो उस समय ये जो महिलाओं का विशेष रूप से जो सीमा विशेष जिसमें वो सिंदूर दान इत्यादि करते हैं, तो उस समय जो मांग निकाली जाती है, केश वेश किया जाता है, तो वहां सीमांतः शब्द बनना चाहिए। परंतु अत्र पररूपे कृते सति सीमन्तः। तो सीमन्तः इत्यत्र अत्र सीमन शब्दः उत्र सीम शब्दः अकारान्तोऽपि अस्ति, आकारान्तोऽपि सीमा शब्दः सीमन शब्दः इत्यपि भवति। अत्र अन इत्यस्य समग्रस्य टी भागस्य पररूपे कृते सति सीमन्त इति शब्दः भवति। अन्यथा तो यदि आकारान्तः शब्दः तदा आकारस्य पररूपं भविष्यति, तदापि सीमन्तः इति शब्दः भविष्यति।
अथ च केशवेशः अर्थः नास्ति तदा सीमान्तः इति शब्दः, तदा तु तत्र सवर्णदीर्घं विधाय सीमान्तः इति शब्दः तत्र निष्पद्यते। एवमेव अग्रे अग्रिमः शब्दः वर्तते मनीषा इति। मनसः ईशा मनीषा इत्येवं तत्र समासं विधाय मनः शब्दात् अनन्तरम् ईशा इति शब्दे उत्तरे सत्यां मनस् इत्यत्र अस् इति भागस्य अचोन्त्यादि टी इत्यनेन सूत्रेण टी संज्ञायां सत्याम् अस् इति समग्रम् एव स्वरूपं पररूपादेश पररूप स्वरूपे तत्र पररूपः सकन्द्वादेश पररूपं वाच्यम् इति वार्तिक वचनात् अत्र पररूपे कृते सति मन ईशा मनीषा इत्येवं रीत्या मनीषा शब्दस्य निष्पत्तिर्भवति। एवमेव हलीसा, अत्रापि हलस् ईशा हलीसा एवं लांगलीसा, लांगल और ईशा लांगलीशा। एवमेव पतंजलि, पतंजलि इत्यत्रापि पतत् अंजलिः, पतंजलि अत् इत्यस्य समग्रस्य टी स्वरूपस्य पररूपे कृते सति पतंजलि शब्दः निष्पद्यते। सारंगः पशुपक्षिणोः, इदानीं समयः अतिक्रान्तः वर्तते, परन्तु तथापि एतद् वार्तिक वचनं सरलं वर्तते, अतः अत्र अस्य वार्तिक वचनस्य अथ च अग्रिम वार्तिक वचनस्य निरूपणम् अत्र क्रियते। पशुपक्षिणोः अर्थे सति सारंगः इति शब्दः भवति। सार और अंग इस अवस्था में यदि पररूप नहीं करेंगे तो सारांग बनेगा, और पररूप कर देते हैं टी को तो सारंग बन जाएगा। सारंगः पशु पक्षिणोः, पशु या पक्षी अर्थ हो तो सारंग शब्द की निष्पत्ति होगी, अर्थात वहां पररूप होगा। और जब नहीं है सारंग, पशु पक्षी अर्थ नहीं है, तो सारांग है ना, यहाँ पर अर्थ दूसरा आ जाएगा। तो सारांग वहां पर श्रवण दीर्घ होगा, वहां पर रूप नहीं होगा। इसी प्रकार के आकृति गण है यह सकंद्वादी गण। तो सकंद्वादी गण में बहुत सारे ऐसे शब्द आते हैं, जैसे कि मार्तंड है, अब मृत अग्रे अंड, और आगे अण धातु अण प्रत्यय कर लेते हैं तद्धित का, तो आदिच को वृद्धि करके मार्त, वैसे यहाँ संधि विच्छेद ऐसी करनी चाहिए, मार्त अग्रे अंड, फिर यहाँ पर पररूप करके मार्तंड, क्योंकि वो तद्धित वाली वृत्ति को अण प्रत्यय करके हमरा करके वो बाद में कभी जब तद्धित आएगा तब बतलाएंगे, पर फिलहाल तो आप मार्त अग्रे अंड मार्तंड ऐसा संधि विच्छेद करके मार्तंड का अर्थ सूर्य होता है। तो इसी आकृति वाले और भी शब्द हैं, जहां कहीं भी मिल जाए वहां सवर्ण दीर्घ की जहां जहां स्थिति आ रही हो और उस सवर्ण दीर्घ करने पर रूप की सिद्धि नहीं हो रही हो, तो वहां पर यह एक रास्ता निकाला है, टी संज्ञा वाला रास्ता, वहां पर रूप करके आप उन शब्दों के स्वरूप की सिद्धि कर सकते हो। ऐसे ही एक और वार्तिक आ रही है, ओतोष्ठेव समासे वा, ओतु और ओष्ठ इन दो शब्दों के परे रहते विकल्प से पर रूप होगा समास में, जैसे स्थूल अग्रे ओतु। अब यहाँ पर स्थूलस चासव ओतु, मोटा मोटा बिड़ाल, कश्चित स्थूल स्थूल कायः बिलाडः बिड़ालः, तो स स्थूल ओतु, तो स्थूल अग्रे ओतु, यहाँ पर तो वृद्धि होनी चाहिए, तो समास यहाँ है ही है, समास कर लिया आपने, स्थूलस चासो ओतु स्थूल ओतु, कर्मधारय समास कर लिया। तो समास में ओतु शब्द परे रहते वहां पर रूप विकल्प से होगा, जो पर रूप हो जाएगा तो स्थूलोतु, और पर रूप नहीं होगा तो वृद्धि हो जाएगी स्थूलौतु। ऐसे ही ओष्ठ शब्द परे रहते उदाहरण दे रहे हैं, बिंब अग्रे ओष्ठ, बिंब बिंबस्य यहाँ बहुब्री समास होगा बिंबोष्ठा में, क्या यहाँ समास होगा, बिंब नाम का कोई एक फल होता है जो लाल वर्ण का होता है, तो बिंब फलवत
रक्त वर्ण ओष्ठौ यस्य, ऐसा हम अर्थ लेकर के यहाँ पर बहुब्रीहि समास करेंगे। और बिंब शब्द से ओष्ठ शब्द पर में है, बहुब्रीहि समास है, तो यहाँ पर भी विकल्प से टी संज्ञा होगी। विकल्प से टी संज्ञा होगी या पर रूप होगा। टी संज्ञा होती है तो सकंद्वा वाच्यम से पर रूप हो जाएगा। और यदि इसी सूत्र से पर रूप करना है, इसी वार्तिक से ही करना है पर रूप विकल्प से, तो साक्षात पर रूप कर दीजिए। टी संज्ञा इत्यादि की आवश्यकता नहीं है, साक्षात पर रूप कर दीजिए, तो परिणाम वही होगा। विकल्प से होगा तो एक बार पर रूप हो जाएगा तो बिंबोष्ठ, और पर रूप नहीं होगा तो वृद्धि हो जाएगी बिंबौष्ठ। समासे किम, तो कहा तवौष्ठ, तब अग्रे ओष्ठ, यहाँ पर समास नहीं है, यहाँ तो दोनों पद एक साथ हैं। नहीं तो समास होने पर तो दोष्ठ बनेगा, तवोष्ठ न बन करके त्वदोष्ठ। इस तरह से त्वत् एक आदेश होगा, तुमाव एक वचने। खैर वो एक अलग चीजें हैं, समास होने पर स्थितियां दूसरी बनती हैं। तो यहाँ समास न होने के कारण यहाँ पर रूप एक आदेश विकल्प से भी नहीं होगा, तो नित्य ही वृद्धि होकर के तवोष्ठ यह प्रयोग बनेगा। यहाँ का प्रकरण सरल था, इसलिए मैंने यहाँ तक इस तरह से, इसमें कुछ ज्यादा विचारणी नहीं है, तो फिर भी ध्यान देने योग्य है। थोड़ा भी ध्यान इधर से उधर होगा तो स्थिति डमाडोल होगी। इसलिए इन स्थितियों को पूरा करते हुए अब हम ओमांगोश्च की कथा कल की कक्षा में दिखाएंगे। आज इतना ही करके कक्षा पूर्ण करते हैं। आपका कोई जरूर कोई प्रश्न हो तो स्वागत है। कश्चित् प्रश्नस्य